यस श्री गुरुभ्यो नमः हरि ओम निधाय हृदि विश्वेशं विधाय गुरुवंदनं बालानां सुखबोधाय क्रियते तर्कसंग्रहः इत्यस्ति। ह्यस्तनपाठे अस्माभिः पारिभाषिकपदार्थानां विषये किञ्चित् दृष्टं तावदेव, केवलं प्रवेशः कृतः तावदेव। इदानीं ग्रन्थस्य आरम्भः भवतु, मध्ये मध्ये किमपि यदि ते विषयाः यदि भवन्ति तस्य निरूपणं भवति। एतदनुसारेण आदौ तर्कसंग्रहस्य इदं मङ्गलाचरणमस्ति। कथमस्ति क्रमः? तर्कसंग्रहः इति ग्रन्थः, तस्य न्यायबोधिनी इति व्याख्या अस्ति। गोवर्धनसुधी इत्यनेन निर्मितमस्ति तदेव पुस्तकं तत्। एवं तर्कसंग्रहस्यैव तर्कसंग्रहदीपिका इति व्याख्यानमस्ति, अन्नंभट्टेनेव रचितमस्ति। तदपि किञ्चित् विस्तृतरूपमस्ति तर्कसंग्रहस्य। अन्ततो गत्वा तस्य बुद्धौ किमस्ति इत्युक्तौ सप्तपदार्थप्रतिपादनं कर्तव्यमस्ति। तर्कसंग्रहे तावत् किञ्चित् संक्षेपेण सः निरूपितवान्। तर्कसंग्रहदीपिकायां तु किञ्चित् तस्य विस्तारः दृश्यते। पश्यता, आदौ श्लोकार्थः एवं भवति। निधाय हृदि विश्वेशं विधाय गुरुवन्दनम्। विश्वेश्वरं हृदि निधाय गुरुवन्दनञ्च विधाय बालानां सुखबोधाय मया तर्कसंग्रहः क्रियते इति प्रतिज्ञातेन कृतः। अत्र निधाय हृदि विश्वेशम् इत्यस्य अभिप्रायः कः? विश्वेश्वरं हृदि निधाय इत्युक्तौ किं भूतले घटः तत्र स्थापितः इतिवत् मनसि ईश्वरः स्थापितः इति वक्तुं शक्यते वा? तर्हि निधाय इति शब्दस्य कः अर्थः इत्युक्तौ, निधाय इत्युक्तौ नितरां तद्ध्यानपरो भूत्वा इत्यर्थः कर्तव्यः। विश्वेश्वरं हृदि निधाय इत्यस्य अभिप्रायः कः? सदा तद्ध्यानपरः अहम् इदानीं भूत्वा गुरुवन्दनञ्च विधाय। तत्र कथमस्ति? देवतावन्दनं तेन कृतं, ततः परं गुरुवन्दनञ्च करोति। इदम् अत्यन्तं प्रसिद्धमस्ति। यस्य देवे परा भक्तिः यथा देवे तथा गुरौ तस्येते अकथिताः अपि अर्थाः प्रकाशन्ते महात्मनः इति। अपि अर्थाः इति प्रकाशन्ते महात्मनः इति नाम, यस्य पुरुषस्य नाम भगवति या भक्तिरस्ति तत्सदृशी एव भक्तिः यदि गुरोः उपरि अपि वर्तते, तस्य अकथिताः अपि अर्थाः प्रकाशन्ते इति। गुरुस्मरणस्य नाम गुरूणाम् उपरि भक्तिकरणस्य तादृशं माहात्म्यं शास्त्रेषु प्रदर्शितमस्ति। अतः गुरुवन्दनञ्च विधाय बालानां सुखबोधाय तर्कसंग्रहः क्रियते। अत्र इदं प्रसिद्धमस्ति, सामान्यतः सर्वे जानन्ति। बालानां सुखबोधाय इत्यस्य अभिप्रायः कः? बाल इति शब्दस्य न तु अधीत काव्यव्याकरणादिमत्वे सति अनधीत न्यायशास्त्रवत्वं बालस्य लक्षणं, न्यायशास्त्रत्वं बालस्य लक्षणम् इति। बालः इत्युक्तौ यः स्तन्यपानं करोति तादृशः बालः इति नास्ति अत्र अर्थः। तर्हि बालशब्दस्य अधीत काव्यव्याकरणादिमान् सः अनधीत न्यायशास्त्रं तादृशः यः, तस्य कृते इदम् उपकाराय भवति। न तु किमपि न जानाति, सः रामशब्दमपि न जानाति संस्कृते, सः आगत्य तर्कसंग्रहं शृणोति चेत् तस्य उपयोगः न भवति। इदानीं पश्यत, दीपिकायाः मङ्गलाचरणं। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुर्वे तर्कसंग्रहदीपिकाम् इत्यस्ति। विश्वेश्वरं साम्बमूर्तिम्, अम्बया सहितं साम्बं नाम पार्वती सहितं सः नमस्करोति इत्यर्थः। साम्बमूर्तिं विश्वेश्वरं प्रणिपत्य गिरां गुरुं। गिरां गुरुम् इत्युक्तौ सरस्वती इत्यर्थः। गिरा नाम वाणी इति। तस्य गुरुः इत्युक्तौ प्रवर्तिका नाम अभिमानिनी या वर्तते सरस्वती। गिरां गुरुञ्च प्रणिपत्य सरस्वतीञ्च प्रणिपत्य टीकां शिशुहितां कुर्वे। पश्यत, तर्कसंग्रहे तेन प्रतिपादितमस्ति, परन्तु इतोपि विशदतया तस्य प्रतिपादनीयमस्ति। शिशुहिताम् इमां टीकां कुर्वे तर्कसंग्रहदीपिकाख्याम्
इति तस्य अभिप्रायः। इतः परं ग्रन्थे प्रविशामः। चिकीर्षितस्य ग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थं शिष्टाचारानुमितिश्रुतिबोधितकर्तव्यताकम् इष्टदेवतानमस्कारात्मकं मङ्गलं शिष्यशिक्षायै ग्रन्थतो निबध्नन् चिकीर्षितं प्रतिजानीते निधायेति इत्यस्ति। अस्य अभिप्रायः कः? चिकीर्षितस्य इत्यस्य कर्तुम् इच्छा चिकीर्षा, तस्य चिकीर्षितस्य। इदानीं कर्तुम् इच्छा वर्तते तर्कसङ्ग्रहः, तर्कसङ्ग्रहदीपिका इत्याख्यः अयं ग्रन्थः। सः इदानीं लेखनार्थं सः उपविष्टः अस्ति। तं ग्रन्थं लिखितुं सः उपविष्टः। तस्य ग्रन्थस्य निर्विघ्नतया परिसमाप्तिर्भवतु इति। नाम ये विघ्नाः सन्ति तस्य निर्वर्तनं भवतु, ततः परं समीचीनतया समाप्तिश्च भवतु, ग्रन्थस्य प्रसिद्धिरपि भवतु इति निर्विघ्नपरिसमाप्त्यर्थं सः मङ्गलाचरणं करोति। कीदृशं तद् मङ्गलाचरणम् इत्युक्तौ शिष्टाचारानुमितश्रुतिबोधितकर्तव्यताकम्। शिष्टानाम् आचारः, शिष्टाचारेण अनुमिताया श्रुतिः तादृशश्रुतिबोधितकर्तव्यताकं यत् इष्टदेवता नमस्कारात्मकं मङ्गलम् इत्यर्थः। पश्यतः कथमस्ति। सामान्यतः वयं किमपि कुर्मः, आचरणादिकं कुर्मः। किमर्थम् इत्युक्तौ अस्माकं ज्येष्ठाः तदाचरन्ति, यद्यदाचरति श्रेष्ठः तत्तदेव इतरो जनाः इति भवति खलु। श्रेष्ठाः यदाचरणं कुर्वन्ति तन्दृष्ट्वा लोकस्तदनुवर्तते इति। अतः किं भवति, अस्माकं ये ज्येष्ठाः तादृश आचरणं ते कृतवन्तः, तम् आचरणं वयं पश्यामः। इदानीं ते किमर्थं कुर्वन्ति इत्युक्तौ तज्ज्येष्ठाः कृतवन्तः इति अभिप्रायः स्यात्। तर्हि तस्य मूलं किमपि भवति खलु। तर्हि इदानीं तस्य उपरि यदि गच्छामः, ऋषिपर्यन्तं गच्छामः, तर्हि ऋषयः तु तूष्णीं न कुर्वन्ति। कश्चन तत्र किञ्चित् तत्र कारणं भवति। तत्र किं कारणम् इत्युक्तौ वेदबोधितम् इति कृत्वा ते कुर्वन्ति। तर्हि शिष्टानाम् अयं शिष्टः, तर्हि अनेन आचरणं क्रियते इत्युक्तौ तत्र अवश्यं श्रुतिः प्रमाणं स्यात् इति। शिष्टाचारेण अनुमिता श्रुतिः, श्रुतेः अनुमानं भवति अस्माकं, सम्यक् अस्ति। शिष्टाचार अनुमिता श्रुतिः, विघ्नध्वंसकामो मङ्गलमाचरेत इति श्रुतिः स्यात्, समाप्तिकामो मङ्गलमाचरेत इति श्रुतिः स्यात्। इति कथम् इदानीं तस्य उपरि सः शिष्टः इति तथा अस्माकं बुद्धिरस्ति। अयं करोति इत्युक्तौ अवश्यं तत्र किमपि प्रमाणं भवेदेव इति। तर्हि अयं शिष्टः चेत् अस्य आचारं पश्यामः। आचारं दृष्ट्वा किं भवति अस्माकम् इत्युक्तौ अयम् आचरति इत्युक्तौ तत्र श्रुतिरेव प्रमाणं स्यात्। यतोहि सः सर्वं पठितवान्, पठित्वा तस्य आचरणं करोति इति। शिष्टाचारेण अनुमिताया श्रुतिः तादृशश्रुत्या बोधितं कर्तव्यं मङ्गलं कर्तव्यं। समाप्तिकामः मङ्गलमाचरेत, विघ्नध्वंसकामो मङ्गलमाचरेत इति श्रुतिबोधितकर्तव्यताकं यत् मङ्गलं। कीदृशं मङ्गलम् इत्युक्तौ इष्टदेवता नमस्कारात्मकं मङ्गलम् इति। तत्र मङ्गलविषयेपि किञ्चित् पश्यामः। इदं सर्वं प्रमेयपाठे उच्यते। मङ्गलं त्रिविधं, कायिकं वाचिकं मानसिकम् इति। इदं तु जानन्ति, प्रसिद्धमस्ति। कायिकं मङ्गलम् इत्युक्तौ एवं वयं साष्टाङ्गनमस्कारं कुर्मः, कायिकं मङ्गलं। वाचिकं मङ्गलम् इत्युक्तौ किमपि स्तवनं कुर्मः वयं, कायिक वाचिक मानसिकं, मनसि वयं तत्र मङ्गलं किमपि कुर्मः। एवमेव मङ्गलस्य इतोपि त्रैविध्यमस्ति। नमस्कारात्मकम्, आशीर्वादात्मकं, वस्तुनिर्देशात्मकम् इति तत्र मङ्गलत्रैविध्यमस्ति। इदमपि जानन्ति प्रायः। नमस्कारात्मकं मङ्गलं, नमस्कारात्मकमङ्गले एतत् त्रैविध्यं। नमस्कारात्मकं मङ्गलम् इत्युक्तौ इदानीं नमः नमः इति यत्र श्रूयते तत्र नमस्कारात्मकं मङ्गलं। पश्यत अत्र निधाय हृदि विश्वेशं विधाय गुरुवन्दनम् अथवा विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य इत्यादिकं क्वचित् नमः इति श्रूयते। तर्हि अनेन ज्ञातुं शक्यते इदं नमस्कारात्मकं मङ्गलम् इति। कुत्रचित् भवति आशीर्वादात्मकं मङ्गलम् इति।
यथा उदाहरणं सा मां पातु सरस्वती भगवती निःशेषजाड्यापः इति पातु इति नाम तस्याः आशीर्वादः मयि भवतु इति आशीर्वादात्मकं मङ्गलमिदमस्ति। इतः परं किमस्ति वस्तुनिर्देशात्मकं मङ्गलम्। अत्र किमपि नाम देवतावन्दनं वा गुरुवन्दनं वा किमपि न भवति, साक्षात् विषयप्रवेशः तदेव मङ्गलाचरणं। नाम यदस्ति कण्टेण्ट् अस्ति नाम विषयः यः तदेव आदौ प्रतिपाद्यते। यथा अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरोतो यदिदीवगाह्य स्थितः पृथिव्या इव मानदण्डः कुमारसम्भवे खलु एवं रघुवंशे कुत्र कुमारसम्भवे अडप्पावि कुमारसम्भवे अस्ति स रघुवंशे वा इत्युक्ते एवं कुमारसम्भवे आम् एवं कुमारसम्भवे अस्ति कुमारसम्भवे। तर्हि एतत् किं भवति वस्तुनिर्देशात्मकं मङ्गलम् इति। तथा च साक्षात् विषयप्रवेशः कृतः वस्तुनिर्देशः इदमपि मङ्गलमेव इति। अत्र प्रकृते पश्यता इष्टदेवता नमस्कारात्मकं मङ्गलम् इत्यस्ति। तर्हि नमस्कारत्रैविध्यं यत् प्रदर्शितं तेषु अन्यतमं यत् नमस्कारात्मकं मङ्गलं तदत्र सः आचरति। नमस्कारात्मकं मङ्गलं करोति सः सम्यगेव। एतावत् पर्यन्तं तु अस्माकं स्पष्टम्। इतः परमस्ति अस्तु किमर्थं मङ्गलाचरणं तेन कृतं खलु, ग्रन्थे तस्य निवेशः किमर्थम् इति प्रश्नः। सः कथमस्ति मङ्गलाचरणं सः कृतवान्, कृत्वा ग्रन्थे तस्य निवेशनं करोति। किमर्थमिदम् अपेक्षते इत्युक्तौ तत्र उच्यते शिष्यशिक्षार्थं ग्रन्थादौ निबध्नाति। कदाचित् यदि मम शिष्याः अपि स्वबुद्ध्या पंडिताः भूत्वा किञ्चित् यदि नाम तेषां बुद्धिर्भवति, बुद्ध्यनुसारं ते किमपि ग्रन्थं लिखन्ति, तदा यदि तेषां क्लेशः अनुभूयते तदा तैः इदं ज्ञातव्यं ग्रन्थादौ मङ्गलाचरणं कर्तव्यमिति। अतः शिष्यशिक्षार्थं किं भवति ग्रन्थादौ मङ्गलाचरणं सः निबध्नाति, न केवलं करोति। यदा शिष्याः ग्रन्थमिमं पठन्ति अस्माकं गुरुभिः मङ्गलाचरणं कृतमस्ति, तर्हि अस्य किमपि कारणमस्ति। किं कारणमित्युक्तौ विघ्नाः मा भवन्तु इति इदं मनसि निधाय शिष्यशिक्षार्थं ग्रन्थादौ गुरुः निबध्नाति निधायेति। इतः परं सामान्यतः किं भवति इत्युक्तौ तर्कसङ्ग्रहे नाम न्यायबोधिन्यां दीपिकायां मुक्तावल्यां दिनकर्यां च मङ्गलवादः इति मङ्गलं किमर्थं कर्तव्यम् इत्येव चर्चा सम्यक् भवति। मङ्गलवादः किमर्थं मङ्गलाचरणं कर्तव्यम् इति किञ्चित् बोर् अपि भवति, परन्तु सम्यक् अस्ति विषयः। ननु मङ्गलस्य समाप्तिसाधन तदेव इदानीं कथमस्ति शिष्यजिज्ञासा। मङ्गलाचरणं मास्तु, किमर्थं मङ्गलाचरणं कर्तव्यं कश्चन भवति, किमर्थमपेक्षते इदं सर्वं। कदा किं भवति एतादृशं यदि ते लिखन्ति तदा अस्य माहात्म्यं किमस्ति इति ज्ञातुं शक्यते। केवलं मङ्गलाचरणं चेत् अस्तु मङ्गलं कर्तव्यमिति मया उपदिष्टं, भवन्तः अपि कुर्वन्ति, परन्तु अत्र सप्रमाणं निरूप्यते तैः मङ्गलाचरणं किमर्थं कर्तव्यं, तत्र किं कारणं, कथं तस्य कारणत्वम् इत्यादिकं सर्वं तत्र निरूपितमस्ति। पश्यत मङ्गलस्य समाप्तिसाधनत्वं, ननु मङ्गलस्य समाप्तिसाधनत्वं नास्ति। समाप्त्यर्थं मङ्गलाचरणं कृतम् एवं खलु, ननु मङ्गलस्य समाप्तिसाधनत्वमेव नास्ति। किमर्थमित्युक्तौ मङ्गले कृतेपि पश्यत अत्र सर्वत्रापि पुस्तकेषु इदं मिस्प्रिण्ट् अस्ति। मङ्गले कृतेपि किरणावल्यादौ मङ्गलाभावेपि कादम्बर्यादौ इत्यस्ति, परन्तु व्यस्तं कर्तव्यं तत्। मङ्गलाभावेपि किरणावल्यादौ मङ्गलसत्त्वेपि कादम्बर्यादौ इति स्यात्। सर्वत्रापि मिस्प्रिण्ट् अस्ति तत्। पश्यत इदानीं मङ्गले कृतेपि कादम्बर्यादौ मङ्गलाभावेपि किरणावल्यादौ समाप्ति असमाप्ति दर्शनात् अन्वयव्यतिरेकाभ्यां व्यभिचारात् इति चेत् न। एतावत्पर्यन्तं किञ्चित् पश्यामः। अस्माकं कथमस्ति कारणताग्रहः कश्चन वर्तते। कारणताग्रहः इदं प्रमेयमस्ति, सम्यक् ज्ञातव्यमिदं। मङ्गलं समाप्ति कारणम् इति कारणताग्रहः अस्ति।
तादृशकारणता ग्रहः भवति खलु तं प्रति किं कारणं ग्रहः इत्युक्तौ ज्ञानम् एवं खलु तर्हि तादृशकारणताग्रहं प्रति किं कारणम् इत्युक्तौ अन्वयसहचारज्ञानं व्यतिरेकसहचारज्ञानम् एतदुभयं कारणं भवति अत्र अन्वयसहचारः नाम कः अन्वयसहचारः व्यतिरेकसहचारः अन्वयव्यभिचारः व्यतिरेकव्यभिचारः कः पदार्थः इति ज्ञात्वा अग्रे गच्छामः पश्यतः तत्सत्त्वे तत्सत्त्वम् इति इदं किमस्ति अन्वयसहचारः किमस्ति तत्सत्त्वे तत्सत्त्वं नाम कारणसत्त्वे कार्यस्य सत्त्वम् अन्वयसहचारः व्यतिरेकसहचारः इत्यस्य अभिप्रायः कः तदभावे तदभावः परिष्कारः कश्चन वर्तते लक्षणं किञ्चिदस्ति तदग्रे पश्यामः इदानीं प्रविशामः विषये किमस्ति तदभावे तदभावः कारणमपि नास्ति कार्यमपि नास्ति सम्यक् अस्ति कारणमपि नास्ति कार्यमपि नास्ति इदं किमस्ति व्यतिरेकसहचारः अन्वयव्यभिचारः कः अस्ति तदभावेपि नाम कारणसत्त्वेपि कार्याभावः सम्यक् चिन्त्यतां कारणसत्त्वेपि कार्यं नास्ति चेत् तदा किं भवति अन्वयव्यभिचारः भवति कुत्रचित् कारणमस्ति परन्तु कार्यं न भवति तत्र किमस्ति अन्वयव्यभिचारः व्यतिरेकव्यभिचारः इत्यस्य कः अभिप्रायः कारण अभावेपि कार्यम् उत्पद्यते किमपि नास्ति बहु टेन्शन् किमपि मास्तु अस्मिन् विषये अन्वयसहचारः व्यतिरेकसहचारः एतत् एकं सेट् अस्ति एतत् जानीमः तत्सत्त्वे तत्सत्त्वम् इस् इक्वल् टु अन्वयव्यभिचारः तदभावे तदभावः व्यतिरेकव्यभिचारः समापयामः अन्वयसहचार एतद्वयम् अन्वयव्यभिचार इत्यस्य कः अभिप्रायः कारणमस्ति तथापि कार्यं नोत्पद्यते कारणसत्त्वेपि कार्यं नास्ति तत्सत्त्वेपि तदभावः व्यतिरेकव्यभिचारः इत्यस्य अभिप्रायः कः तदभावेपि नाम कारणाभावेपि कार्योत्पत्तिः तत्सत्त्वं तावदेव इदानीं पायिण्ट् मध्ये प्रविशामः कारणताग्रहः अस्ति खलु नाम मङ्गलं समाप्तिकारणम् इति कारणताग्रहः अस्ति तं प्रति किं कारणं भवति इत्युक्तौ तयोः कारणत्वम् इत्युक्तौ अन्वयसहचारस्य व्यतिरेकसहचारस्य अर्थात् कथं तद् उपपादनीयम् इत्युक्तौ मङ्गलसत्त्वे समाप्तिसत्त्वम् इति अन्वयसहचारस्य मङ्गल अभावे समाप्त्यभावः इति व्यतिरेकसहचारस्य यदि निश्चयः वर्तते तदा मङ्गलं समाप्तिकारणम् इति अस्माकं कारणताग्रहः भवति लौकिकं किञ्चित् पश्यामः पश्यतः सर्वदा अस्माकं जीवने कारणतानिश्चयः भवति खलु अस्माकम् अयम् अत्र कारणं भवति इदानीम् उदाहरणार्थं नवीनः अत्र उपविष्टः अस्ति सः वैयाकरणसिद्धान्तकौमुदी कक्षां स्वीकरोति तत्सत्त्वे नवीनसत्त्वे कक्षा भवति नवीन अभावे कक्षा न भवति अनेन किं ज्ञायते ओ नवीनः कक्षां प्रति कारणं भवति इति अभिप्रायः लब्धः खलु न अस्य सत्त्वे इदं कार्यम् अवश्यं भवति नाम एनं विना इदं कार्यं न उत्पद्यते इदं नैव सम्भवति चेत् अवश्यम् अयं तत्र एतत् कार्यं प्रति कारणं भवति इति ज्ञायते खलु सम्यक् अस्ति तथैव मङ्गलं समाप्तिकारणं मङ्गलं समाप्तिं प्रति कारणम् इति कश्चन निश्चयः अस्ति एतादृशनिश्चयः यदि अस्माकम् अपेक्षते तदा मङ्गलसत्त्वे समाप्तिसत्त्वम् इति ज्ञातव्यम् अस्माभिः मङ्गल अभावे समाप्त्यभावः इति अन्वयसहचार व्यतिरेकसहचारयोः यदि ज्ञानमस्ति तदा अस्माकं कारणतानिश्चयः भवति यदि पेन् यदि भवेत् अद्य सम्यक् लिखित्वा अहं दर्शयामि स्म वस्तुगत्या किञ्चित् नूतनं वा पुरातनं वा लिखति चेत् पर्याप्तं स्म पश्यतः एवमस्ति
सम्यक् मंगलम समाप्ति कारणम इदं किमस्ति कारणता ग्रहः सम्यक् अस्ति मंगलम समाप्ति कारणम इति अयं कारणता ग्रहः अस्ति ओके एतद् यदि उत्पादनीयमस्ति तर्हि एतत् प्रति कारणद्वयमस्ति अन्वय सहचारज्ञानम् व्यतिरेक सहचार ज्ञानम् ओके पश्यतु मंगलम समाप्ति कारणम इति कारणताग्रहः तर्हि यदि इदम् उत्पादनीयमस्ति अस्माभिः तर्हि अन्वय सहचार ज्ञानम् अपेक्षते अन्वय व्यतिरेक सहचार ज्ञानं च अपेक्षते यदि इदम् एतदुभयं वर्तते तर्हि अस्माकं किं भवति मंगलं समाप्ति कारणम् इति कारणताग्रहः अस्माकं सम्यक् भवितुम् अर्हति चिन्ता एव नास्ति परन्तु इदानीं कथमस्ति इत्युक्तौ अस्माकम् अन्वय व्यभिचार ज्ञानमस्ति चार ज्ञानम् एवं व्यतिरेक अन्वय व्यभिचार ज्ञानं व्यतिरेक व्यभिचार ज्ञानं च वर्तते किमस्ति इत्युक्तौ मंगलं कृतं तथापि कादम्बर्यादौ समाप्तिः न दृश्यते मंगलं नैव अनुष्ठितं परन्तु किरणावल्यादौ समाप्तिर्दृष्टा कथं चिन्तनीयमस्ति अस्माभिः कक्षां प्रति गुरुः कारणम् इति अस्ति अस्माकं बुद्धौ यदि गुरुं विनापि कक्षा तत्र भवति तर्हि तादृश कक्षां प्रति गुरुः कारणमिति वक्तुं शक्यते वा अस्माकं तथा मनस्थितिः सम्पन्ना इदानीम् अन्वय व्यभिचार ज्ञानं व्यतिरेक व्यभिचार ज्ञानं च इदानीं सम्पन्नमस्ति अस्माकं सम्यक् अस्ति किं जातं तत् कीदृशम् इत्युक्तौ कादम्बर्यादौ किरणावल्यादौ च मङ्गलसत्त्वेपि कादम्बर्यादौ समाप्तिर्न जाता मङ्गल अभावेपि विदौट् मङ्गल अभावेपि किरणावल्यादौ समाप्तिर्दृष्टा तथा च किं जातम् एतदुभयं किं करोति इत्युक्तौ एतदुभयं प्रतिबध्नाति वह्निः उष्णः इति यदि ज्ञानमस्ति भवतां तर्हि वह्निः शीतः इति ज्ञानं भवति वा भवतां नास्ति किमर्थं न भवति वह्निः उष्णः इति ज्ञानं वह्निः शीतः इति ज्ञानं प्रतिबध्नाति सः नैव उत्पद्यते तद् ज्ञानं तद्वदेव किं जातमस्ति अस्माकम् अन्वय व्यभिचार ज्ञानं किं करोति इत्युक्तौ अन्वय सहचार ज्ञानं प्रतिबध्नाति व्यतिरेक व्यभिचार ज्ञानं किं करोति इत्युक्तौ व्यतिरेक सहचार ज्ञानं प्रतिबध्नाति तर्हि अस्माकं किं जातमस्ति अन्वय व्यतिरेक व्यभिचार ज्ञानद्वाभ्याम् एतत् सहचार ज्ञानद्वयं नोत्पद्यते तर्हि सहचारद्वयं यदि नोत्पद्यते तर्हि मंगलं समाप्ति कारणमिति कारणता निश्चयः नोत्पद्यते एकैकत्र लिङ्क् अस्ति ओके तदेव सः उक्तवान् मंगलं न विघ्नध्वंसं प्रति न वा समाप्तिं प्रति कारणं तत् मुक्तावल्यां इयं पङ्क्तिर्वर्तते अत्र मंगलस्य समाप्ति साधनत्वं नास्ति सः कारणतः पश्यतः अस्य डैरेक्ट् अपोस् कृतवान् सः मंगलं समाप्ति कारणम् इति कारणताग्रहः अस्ति खलु मंगलस्य समाप्ति कारणत्वं नास्ति किमर्थं मंगलाभावेपि किरणावल्यादौ मंगलसत्त्वेपि कादम्बर्यादौ तत्र समाप्ति अदर्शनात् तर्हि अन्वय व्यतिरेकाभ्यां व्यभिचारात् सः साक्षात् उक्तवान् इदानीं केवलं पङ्क्तिं तत्र वयं पठामः इत्युक्तौ किमपि न ज्ञायते एवं क्रमेण गन्तव्यं तर्हि ज्ञातुं शक्यते सम्यक् अस्ति इदानीं पङ्क्तिं पठामः पश्यतः ननु मंगलस्य समाप्ति साधनत्वं नास्ति किमर्थं
मंगले कृतेपि किरणावल्यादौ समाप्त्य दर्शनात् मंगल इदम् अस्तु मंगलाभावेपि कादम्बर्यादौ समाप्ति दर्शनात् च अन्वय व्यतिरेकाभ्यां व्यभिचारात् ओके केवलं पठामः चेत् तत्र कः सम्बन्धः अनयोः इति वद् भाति इति चेत् नास्ति इदं समीचीनं नास्ति भवता यद् गृहीतमस्ति इदं समीचीनं नास्ति किमर्थमित्युक्तौ पश्यतः किरणावल्यादौ सः तस्य वारणमपि कर्तव्यं खलु इदानीं वारणमपि कर्तव्यं वारणं कथं करोति सः स्टेप् अनुसारमेव गन्तव्यं कथमित्युक्तौ सः व्यभिचारद्वयं वारयति आदौ व्यभिचारद्वयवारणमिति सम्भवति तर्हि सहचारज्ञानद्वयम् उत्पद्यते सहचारज्ञानद्वयमिति उत्पद्यते तर्हि कारणतानिश्चयः आटोमेटिक्लि भवति सः व्यभिचारद्वयमिदानीं निर्वर्तयति कथमित्युक्तौ पश्यतः किरणावल्यादौ मङ्गलबाहुल्यात् समाप्त्यभावः कादम्बर्यादौ इदं व्यस्तं कर्तव्यं कादम्बर्यादौ विघ्नबाहुल्यात् समाप्त्यभावः किरणावल्यादौ च ग्रन्थात् बहिरेव मङ्गलं कृतम् अतः न व्यभिचारः पश्यतः कथमस्ति तत्रापि कारणमस्ति कार्यं जातम् इत्येव कादम्बर्यादौ मङ्गलसत्त्वेपि तत्र समाप्तिर्नास्ति इति आपाद्यते भवता इदं सम्यक् नास्ति यतोहि तत्र मङ्गलमस्ति परन्तु विघ्नबाहुल्यात् तत्र समाप्तिर्न जाता कथमस्ति एकः केन्सर् रोगी अस्ति सः क्रोसिन् स्वीकरोति चेत् सम्यक् भवति वा तस्य सः समीचीनः भवति वा नास्ति तस्य यादृशं नाम यादृशः क्लेशः अनुभूयते तस्य निवारणार्थं यथा औषधि उपचारादिकं तेन कर्तव्यं भवति तत्तेन कर्तव्यं सः अहं डोलो 650 वक्ष्यामि मम केन्सर् गच्छति इत्युक्तौ भवति वा कादम्बरीस्थले तज्जातमस्ति तस्य विघ्नबाहुल्यमस्ति सः एकं किञ्चित् मङ्गलाचरणं कृत्वा सः मङ्गलमस्ति समाप्तिर्न जाता इति विचारः नापादयितुं शक्यते इदानीं सम्यक् अस्ति अतः तत्र कारणमस्ति इति स्वगते कारणं नास्ति तत्र कारणम् इत्यस्य अभिप्रायः कः यावन्ति विघ्नानि सन्ति तद् अपशमनार्थं यादृशं मङ्गलम् अपेक्षते तादृशं मङ्गलं तत्र कारणं भवति प्रकृते तादृशं मङ्गलमस्ति वा नास्ति कादम्बर्यादौ किमर्थं ग्रन्थसमाप्तिर्न जाता इत्युक्तौ मङ्गलमेव नास्ति अतः ग्रन्थसमाप्तिर्न जाता सम्यक् अस्ति कारणमपि नास्ति कार्यमपि नास्ति भवद्भिः एवं नापादनीयं कारणमस्ति तथापि कार्यं न सञ्जातं विचारः नापादनीयः कारणमेव नास्ति तत्र कार्यमपि नास्ति तर्हि किरणावलीस्थले किमस्ति इत्युक्तौ किरणावल्यां ग्रन्थात् बहिरेव मङ्गलं कृतमस्ति तत्रापि मङ्गलमस्ति ग्रन्थकारः किं कृतवान् इत्युक्तौ ग्रन्थे तस्य निवेशनं न कृतवान् सः ग्रन्थात् बहिः तस्य मङ्गलाचरणं तु अस्ति वयं किं चिन्तयामः ओ किरणावल्यां मङ्गलाचरणमेव नास्ति समाप्तिर्जाता तर्हि व्यभिचारः अस्ति इति चिन्तयामः परन्तु तथा नास्ति ग्रन्थात् बहिरेव तत्र मङ्गलाचरणं कृतमस्ति अतः कारणमपि अस्ति कार्यमपि अस्ति तत्र सर्वत्र कार्यात् कारणानुमानमिति इदानीं घटः उत्पन्नः इत्युक्तौ मृत् अस्ति तत्र किं प्रमाणं भो घटः निर्मितः खलु भो एवं खलु पटः निर्मितः अत्र कार्पासः अस्ति तत्र किं प्रमाणं पटः दृश्यते खलु तदेव प्रमाणम् एवं तावदेव इति कार्येण कारणानुमानम् अतः अत्र कार्यं सञ्जातम् इत्युक्तौ अवश्यं कारणमस्ति इत्येव अर्थः तदेव अनुमीयते इतोपि एकं वदामि वा अग्रे आगच्छति तदपि नास्तिकः कश्चन नाम अस्मिन् जन्मनि सः नास्तिकः सः ग्रन्थं रचितवान् तस्य समाप्तिर्जाता इदानीं ग्रन्थात् बहिरेव मङ्गलाचरणं कर्तुं शक्यते इति नास्ति सः नास्तिकः अस्ति तर्हि कथम् इत्युक्तौ ते कल्पयन्ति गतजन्मनि तस्य मङ्गलाचरणं कृतमस्ति अतः तत् पुण्यमस्ति खलु तद् आत्मनि तिष्ठति अतः किं भवति तस्य विघ्नाः नश्यन्ति इति कृत्वा तस्य समाप्तिर्जाता इति कथमपि जन्मान्तरीयं मङ्गलमत्र आनीयते नैयायिकाः तादृशाः सुलभाः इति न चिन्तनीयं ते कथमपि कुत्रचित् किमपि आनयन्ति ते इति अस्ति तर्हि ग्रन्थात् बहिरेव तत्र मङ्गलाचरणं कृतम् अतः ಇವಾಗ ಕ್ಯಾನ್ಸರ್ಗೆ ಕ್ರೋಸಿನ್ ಮದ್ದಾಗಲ್ಲ ಅಂತ ಯಾರು ಕಂಡು ಹಿಡಿದ್ರೆ ಹೇಳ್ರಿ ಅಲ್ಲ ಡಾಕ್ಟರ್ ಅಂದ್ರೆ ಏನು ಇವಾಗ ಡಾಕ್ಟರ್ ಅಲ್ಲ ಹಂಗಲ್ಲ ಇವಾಗ ಡಾಕ್ಟರ್ ರಿಸರ್ಚರ್ ತನಕ ಬೇಡ ಪಾಸ್ಕೃತಮಸ್ತಿಗಲ್ಲ
ಪಾಸ್ ಕೃತಮಸ್ತಿ ವಾ ಕಿಮರ್ಥಂ ಅಸ್ತು. ಇವಾಗ ನಮ್ಮ ಅನುಭವ ಏನಿದೆ, ನಮಗೇನೋ ಬಹಳ ದೊಡ್ಡ ರೋಗ ಬಂದಿದೆ ಅಂತ ತಿಳ್ಕೊಳ್ರಿ, ನಾವ್ ಯಾವ್ದೋ ಒಂದು ಸಣ್ಣ ಮಾತ್ರೆ ಹಾಕೊಂಡ್ರೆ ಅದು ಇದಕ್ಕೆ ಎಫೆಕ್ಟ್ ಆಗ್ತಿಲ್ಲ ಅಂತ ನಮಗೆ ಅನಿಸ್ತಾನೆ. ಡಾಕ್ಟರ್ ಸೈಂಟಿಸ್ಟ್ ಅಂತ ಯಾಕೆ ಹೋಗ್ಬೇಕು? ಅಂದ್ರೆ ಇವಾಗ ಏನಾಗಿದೆ ನೋಡು, ಏನೋ ಒಂದು ಸಣ್ಣ ಮಂಗಳಾಚರಣೆ ಮಾಡಿದನು, ಬಹಳ ದೊಡ್ಡ ಬ್ರಹ್ಮಹತ್ಯಾ ದೋಷ ಇದೆ ಅವನಿಗೆ. ನಾ ಹೇಳ್ತಿರೋದು ಸುಮ್ಮನೆ ಆಯ್ತಾ, ಶಾಸ್ತ್ರದಿಂದ ಹೊರಗೆ ಬಂದ ಸ್ವಲ್ಪ ಆಲೋಚನೆ ಮಾಡೋಣ. ಬ್ರಹ್ಮಹತ್ಯಾ ದೋಷ ಇದೆ ಅವನಿಗೆ, ಏನೋ ಒಂದು ಸಣ್ಣ ಮಂಗಲಾಚರಣೆ ಮಾಡಿದ್ದಾನೆ ಅಂತಂದ್ರೆ ಆ ಬ್ರಹ್ಮಹತ್ಯಾ ದೋಷಕ್ಕೆ ಏನ್ ಬೇಕಾದದ್ದು ಎಷ್ಟು ಮಂಗಲ ಮಾಡಬೇಕು, ಎಷ್ಟು ಅನುಷ್ಠಾನ ಬೇಕು ಅವನಿಗೆ, ಅಂಥದ್ದಿದ್ಯಾ ಈಗ? ಇಲ್ಲ. ಹಾಗಾದ್ರೆ ನಮಗೆ ಕಾರ್ಯ ಆಗ್ಬೇಕು ಅಂತಂದ್ರೆ ನಾವು ಇಷ್ಟು ದೊಡ್ಡ ಘಟವನ್ನ ಅಪೇಕ್ಷೆ ಪಡ್ತಾ ಇದ್ದೀವಿ. ನಮಗೆ ಇಷ್ಟು ಏತಾವತ್ ಪರಿಮಿತಂ ಘಟಸ್ಯ ಸೈಜ್ ಪರಿಮಾಣಾತ್ಮಕಂ ಘಟ ಅಸ್ಮಾಕಂ ಅಪೇಕ್ಷತೆ, ಮಯ ಏತಾವತ್ ಮೃದಾನೀತಂ ಭವತಿ ವಾ ಏತಾವಾನ್ ಘಟ ನ ಭವತಿ. किमर्थम् इत्युक्ते तत्र कारणं तावत् नास्ति, एवं खलु? तद्वदेव अत्रापि मङ्गलम् अस्ति, अमङ्गलं नास्ति इति न वदामः, परन्तु सफिशियेण्ट् मङ्गलम् अत्र अस्ति वा? अस्माकं मङ्गलं समाप्तिं प्रति कारणम् इत्यस्य अभिप्रायः कः? तादृशं मङ्गलं नाम विघ्न अग्रे आगच्छति, विघ्नसमसंज्ञाकं वा बलवत्तरं मङ्गलाचरणम् अपेक्षते इति, तदेव मङ्गलं कारणम्. कश्चन ब्राह्मणः अस्ति, सः घातितः अथवा सारी इति एवम् अग्रे गच्छति सः, तस्य इदं भवति वा, पापः नश्यति वा तस्य? भवतु. अतः किमस्ति इत्युक्तौ कादम्बर्यादौ एवं किरणावल्यादौ च कारणं नास्ति कार्यमुत्पन्नं, कार्यमस्ति कारणं कार्यमस्ति तथापि कारणं नास्ति इति यः व्यभिचारः आपादितः खलु, व्यभिचारद्वयमपि इदानीं वारितम्. कादम्बर्यादौ कारणमेव नास्ति, कार्यमपि नास्ति, समाप्तम्. किरणावल्यादौ ग्रन्थात् बहिरेव मङ्गलाचरणं कृतमस्ति. इदानीं मङ्गलं समाप्तिं प्रति कारणम् इति बुद्धि तत्र कार्यकारणभावः अस्ति. ग्रन्थे विद्यमानं मङ्गलं समाप्तिं प्रति कारणम् इति कुत्रचित् अस्ति वा? नास्ति. सः ग्रन्थात् बहिः मङ्गलाचरणं कृतवान् अस्ति, अतः मङ्गलमस्ति, समाप्तिर्जाता. कार्यकारणं कारणं वर्तते, कार्यं च उत्पन्नम्. अत्र इदं डयाग्राम् आगन्तव्यम्, इदानीं चित्रं प्रति आगन्तव्यं. तर्हि अत्र किं वारितं? व्यभिचारद्वयं वारितं. व्यभिचारद्वयम् इति वारितं तर्हि किं भवति? सहचारद्वयम् उत्पद्यते. सहचारद्वयमिति उत्पन्नं चेत् तर्हि मङ्गलं समाप्तिकारणम् इति कारणताग्रहः अस्माकम् उत्पन्नः. पङ्क्त्या एवं गृहीतुं न शक्यते, किञ्चित् सम्यक् स्पष्टं चिन्तनीयमस्ति अस्माभिः. अवगतं वा एतावत्? मम समयः अपि समाप्तः, श्वः पश्यामः. इदानीं